संस्कृत मातरम् स्वस्ति श्री शुभग्रत्नाम संवत्सरस्य आश्वयुज शुक्लदशम्याः बुधवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य अक्टोबर पंचम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका अनन्या कनिगल्पुला, वार्ता संपादकः सामल मोहनः। सर्वेभ्यः संस्कृत वार्ता वीक्षकेभ्यः संस्कृत भारती संस्कृत नित्य वार्ता समाहारस्य पक्षतः विजयदशमी पर्वदिनस्य हार्दाः शुभाशयाः। अद्यतन वार्ताः। भूतापस्य वर्धनेन प्रपंचे विद्यमानेषु द्विसहस्र नगरेषु गत दशाब्दकाले अर्ध डिग्री सेल्सियस उष्णता अभिवर्धिता इति चाइना देशस्य नंजिंग विश्वविद्यालयस्य वैज्ञानिकाः परिशोधनं कृत्वा ह्यः सूचितवन्तः। केंद्र गृहमंत्री अमित शाह महोदयः ह्यः दिनत्रयात्मक पर्यटनार्थं जम्मू कश्मीरं गतवान्। अस्मिन् पर्यटने ह्यः जम्मू कश्मीरे विद्यमानानि पहरी, गुज्जर, बकरवाल इत्यादीन जाति विशेषान एसटी मध्ये मेलितवान् आसीत्। केंद्रमंत्री श्रीमान अश्विनी वैष्णव महोदयः ह्यः इंडिया मोबाइल कांग्रेस कार्यक्रमे लावा इंटरनेशनल संस्थायाः द्वारा विनिर्मितां 5G चलवाणीमेकाम् आविष्कृतवान् आसीत्। आगामी दीपावली पर्वदिनात् प्रजाभ्यः केवलं 10,000 रूप्यकैः एव एतां 5G चलवाणीं प्रदातुं विचिन्तयति। विजयदशमी पर्वदिनस्य अवसरे अद्य देशे सर्वत्र रावण दहन कार्यक्रमाः वैभवेन प्रचलन्ति। अस्मिन् अवसरे उत्तर प्रदेशस्य गोरखपुर बीटेक विद्यार्थिनः विनूतन परिज्ञानेन स्वचालन्या एव रावण संहारं कृतवन्तः आसन्। भारतस्य रेलवे शाखा अस्य मासस्य प्रथम दिनांकात् 500 रेलयानानां गरिष्ठ वेगं प्रति घंटायां 30-100 संवर्धितवती। अर्थात् प्रत्येकस्य रेलयानस्य वेगः 5% वर्धितः अभवत् इति। आंध्र प्रदेशस्य इंद्रकीलाद्री पर्वते कनकदुर्गा देवी महानवम्याः अवसरे ह्यः महिषासुर मर्दिनी रूपेण भक्तेभ्यः दर्शनं दत्तवती। तथैव तिरुमल क्षेत्रे श्री श्रीनिवासः ह्यः अश्ववाहनस्य उपरि स्थित्वा भक्तेभ्यः दर्शनं दत्तवान्। तेलंगाणायाः मुख्यमंत्री कल्वकुंट्ल चंद्रशेखर रावु महोदयः अद्य विजयदशम्याः अवसरे सर्व प्रजाभ्यः शुभाशयान् प्रकटितवान्। तथैव जनसेना दलाधिपतिः पवन कल्याण महोदयः ह्यः तेलंगाणायाः आंध्र प्रदेशस्य च सर्व प्रजाभ्यः विजयदशम्याः शुभाशयान् प्रकटितवान्। इति वार्ताः। अद्यतनं सुभाषितम्। ब्रह्मे मुहूर्ते बुध्येत धर्मार्थौ चानुचिन्तयेत कायक्लेशांश्च तन्मूलान् वेदतत्त्वार्थमेव च। भावः सूर्योदयात् पूर्वं ब्राह्मे मुहूर्ते उत्थाय धर्मकार्याणि अर्थकार्याणि च साधयितुम् उपायाः चिन्तनीयाः। तदर्थं कार्याणां निश्चयं कृत्वा तदनन्तरं परमात्मनः ध्यानमपि कुर्यात् इति।